उत्तरं किं वदति पुनः इदमपि पदमस्ति इदमपि पदमस्ति अतः प्रकारः पदार्थः तत् इति पदमस्ति चेदिति तस्मात् प्रकारः किम् अस्ति पदान्तः अस्ति सूत्र वदति अनुनासिके परे पदार्थस्य यः स्थाने अनुनासिकः स्यात् अतः सूत्रेण विकल्पेन अनुनासिकः प्राप्तः अस्ति किन्तु वार्तिकमागतम् वार्तिकं वदति अनुनासिकादि प्रत्यये परे मात्र अत्र मात्र इति प्रत्ययः अस्ति अयं च अनुनासिकादि अस्ति अत्र मय प्रत्ययः अस्ति मय इति तत्र विशिष्यते तस्मात् मय इति किमस्ति प्रत्ययः अस्ति अयं च प्रत्ययः अनुनासिकादि अस्ति तर्हि अनुनासिकादि प्रत्यये परे पदान्तस्य यः स्थाने नित्यम् अनुनासिकः भवति तस्मात् प्रकारस्य स्थाने नित्यं प्रकारः भवति तेन तन्मात्रम् तन्मात्रम् चिन्मयम् इति प्रयोगयोः तन्मात्रम् इत्यस्य अर्थः तदेव तदेव इति तन्मात्रम् तन्मात्रम् आनय तदेव चिन्मयम् इत्यस्य चिन्मयम् चिन्मयम् तदेव सूत्रमस्ति अनुस्वारस्य यै परसवर्णः अस्मिन् परस्मिन् पत्रे अस्ति अनुस्वारस्य यै परसवर्णः तस्मात् परसवर्णः इति अनुवर्तते किं वर्तते अस्ति वा
तरी सोहु इति संकेतमस्ति कस्य शब्दस्य तु शब्दस्य तु इत्यस्य षष्ठी विभक्तौ किं रूपं भवति षष्ठी इति वचने तो यथा गुरु गुरु तु इत्यस्य तो इति तस्य अर्थात् तु इत्यनेन कस्य ग्रहणं भवति तवर्णस्य अतः तो इत्यस्य अर्थः तवर्णस्य लि ला इत्यस्य सप्तमी वचनमस्ति अतः लि इत्यस्य अर्थः लकारे तो इत्यस्य अर्थः तवर्णस्य लि इत्यस्य अर्थः लकारे येन सूत्रार्थः भवति लकारे परे तवर्णस्य स्थाने परसवर्णः लकारे परे तवर्णस्य स्थाने पर वर्णः स्यात् इति अथवा लकाराभ्यां हेतुपूर्वस्य तवर्णस्य स्थाने वर्णः स्यात् एक ही जैसा सभी सूत्रों का होता ध्यान रखेंगे आप लोग तो अर्थ बोलने में दिक्कत नहीं होगी ठीक है लकाराभ्यां हेतुपूर्वस्य तवर्णस्य स्थाने परसवर्णः स्यात् किंतु मिलित्वा लिखा हुआ चेत
अयम विकार वस्तुतः अस्य उपरि अस्ति किन्तु केवल उभे अस्य अपि उपरि अस्ति अतः यदि एवं लिखामः चेत् लिखति यत्र इकारस्य उपरि एव नासीत् किं नाम आसीत् इति भावः कदाचित् स्यात् अतः एव ठीक अत्र सन्धिविच्छेदः भवति विद्वान् लकारः अणुमध्ये अस्ति न लण् अत्रैव परेण लकारे
अस्मिन् सूत्रे त्रीणि पदानि सन्ति अन्य आराधित रहते एक शब्दांत उत्तर पदा जाति
दिग्वाचक शब्दानां योगे पंचमी रूप विभक्ति भवति ग्रामात् पूर्वः ग्रामात् परः ग्रामात् उत्तरः ग्रामात् दक्षिणः एवं प्रयोगः किन्तु सूत्राणाम् अर्थकरणकाले द्वयोः एव दिग्वाचक शब्दयोः प्रयोगः कर्तुं शक्यते पूर्वस्य परस्य। तो यदि हम पूर्व का अध्याहार करें तो उदाह पूर्वयोः स्थास्तम्भोः पूर्व सवर्णः भवति अथवा उदाह परयोः स्थास्तम्भोः पूर्व सवर्णः भवति दो अर्थ हो सकते लेकिन दोनों अर्थ तो नहीं होता एक कोई निश्चित तस्मात् समस्या अस्ति उदाह परयोः स्थास्तम्भोः पूर्व सवर्णः भवति इति वदिष्यामः अथवा उदाह पूर्वयोः स्थास्तम्भोः पूर्व सवर्णः भवति इति उदाह सूत्रम् एषा समस्या आगता तो निराकरणाय सूत्रमागतं तस्मात् इत्युक्तस्य समस्या है कि पूर्व को कहें कि पर को कहें तो समाधान के लिए आचार्य सूत्र तस्मा विद्युत्तरस्य तस्मा विद्युत्तरस्य इति सूत्रमस्ति अस्मिन् सूत्रे त्रीणि पदानि सन्ति तस्मा इति उत्तरस्य तस्मा इति उत्तर तस्मादित्युत्तरस्य इति सूत्रमस्ति अस्मिन् सूत्रे त्रीणि पदानि सन्ति ठीक है अचि निर्दिष्टे पूर्वस्य इत्यस्य
निर्दिष्ट पूर्व से कहा था अजब व्यवहित पूर्व यथा अस्मादी तस्मिन् निर्दिष्टे पूर्वस्य अर्थः प्रतिपादितः आसीत् यत् सप्तम्यं पदघटिते सूत्रे निर्दिष्टे पूर्वस्य इति पदद्वये उत्तिष्ठते तथैव अस्यापि अर्थः तस्मात् इति इत्यस्य अर्थः पञ्चम्यन्त पदघटिते सूत्रे पञ्चम्यन्त पदघटिते सूत्रे उत्तरस्य किम् पञ्चम्यन्त पदघटिते सूत्रे उत्तरस्य निर्दिष्टात् इति पदद्वयम् उपदिश्यते अयमेव अर्थः मनसि स्थापितः ग्रन्थौ यत् लिखितमस्ति तत् बुद्धौ नावतरति यथा उदाहस्तास्तम्भो पूर्वस्येति सूत्रमस्ति अस्मिन् सूत्रे उदाह इति पञ्चम्यन्तं पदमस्ति न अतः उदाहस्तास्तम्भो पूर्वस्य इति सूत्रं पञ्चम्यन्तपदघटितमस्ति किमस्ति अतः अस्मिन् सूत्रे निर्दिष्टात् इति पदम् आगच्छति उत्तरस्य इति पदं च उदाहस्तास्तम्भो पूर्वस्य अस्मिन् सूत्रे तस्मात् इत्युत्तरस्य इति सूत्रात् निर्दिष्टात् इति पदम् आगच्छति उत्तरस्य इति पदं च
अस्तु उदाहरणी पदम अस्ति स्थास्तम्भो इति पदम अस्ति पूर्वस्य इति पदम अस्ति गर्भिष्टात् इति पदम आगतम् उत्तरस्य इति पदम अस्ति अत्र सवर्णः इति च सवर्णः ठीक है अगला चलते हैं निर्दिष्टात् उत्तरस्य अनयोः मध्ये समासं करो तर्हि किं भविष्यति निर्दिष्टोत्तरस्य किं भविष्यति निर्दिष्टोत्तरस्य ठीक है उत्तरस्य इति अस्य विशेषणं कर्तव्यम् स्थास्तम्भो स्थास्तम्भो इत्यत्र कामि भक्ति अस्ति किं वचनम् अस्ति तर्हि अस्यापि द्विवचने परिणामः तर्हि किं भविष्यति निर्दिष्टो उत्तरयोः किं भविष्यति उत्तरयोः इत्यस्य स्थाने परयोः इति निर्दिष्ट परयो एवं अपि वक्तुं शक्यते निर्दिष्टोत्तरयो एवं अपि वक्तुं ठीक है निर्दिष्ट परयो इत्यस्य अर्थः निर्दिष्ट इत्यस्य अर्थः अव्यवहितः निर्दिष्ट परयो इत्यस्य अर्थः भवति अव्यवहित परयो अव्यवहित परयो तेन सूत्रार्थः आगच्छति उदाह अव्यवहित परयो स्थास्तम्भो स्थाने पूर्व सवर्ण उदाह अव्यवहित परयो अव्यवहित परयोः स्थास्तम्भोः स्थाने पूर्वसवर्णः स्यात् किमपि परिभाषासूत्रं यथा भवति अस्य प्रयोगे प्रयोगः कस्यचित् परिभाषासूत्रस्य प्रयोगः भवति सूत्रस्य व्याख्यानकाले तस्मादित्युत्तरस्य ते सूत्रस्य प्रयोग उदाहरणे समन्वयः न दर्शयति एतत् सूत्रमस्ति अतः अस्य सूत्रस्य अयम् अर्थः भवति ये सूत्रार्थ को ही परिष्कार कर देते हैं प्रयोग में इसको दिखाने की कोई आवश्यकता यदि तस्मादित्युत्तरस्य ते सूत्रं न स्यात् तरी सूत्रार्था स्यात् उदाह स्थास्तम्भो पुरुषवर्णः स्यात् तदानीं संशयः स्यात् पूर्वयो वा परयोः तद् निराकरणा इदं सूत्रेण इदं सूत्रे अनेन सूत्रेण उक्तं परयोः तस्मात् उदाह अव्यवहित परयोः स्थास्तम्भोः स्थाने पुरुषवर्णः पूर्वस्य ग्रन्थसूत्रमस्ति
तस्मादित्युत्तरस्य इति सूत्रस्य संयोगेन अस्य सूत्रस्य अर्थः अभवत् उदः अव्यवहित परयोः स्थास्तम्भोः स्थाने पूर्वसवर्णः एवम् अर्थे जाते अत्रापि क्लेशः अस्ति संपूर्णस्य स्था इत्यस्य स्थाने पूर्वसवर्णः स्यात् संपूर्णस्य स्तम्भ इत्यस्य स्थाने संपूर्णस्य स्थाने वा पूर्वसवर्णः स्यात् अथवा कस्यचित् एकस्य वर्णस्य स्थाने पूर्वसवर्णः स्यात् यथा अस्माभिः सुत्युपास्या इति प्रयोगस्य सिद्धिः प्रकरणे अस्माभिः पठितम् सुभाधाय उपास्य इति स्थितौ नकारस्य नकारे कृते सुधाय उपास्य एषा अवस्था आसीत् तदा सूत्रम् आगतं संयोगान्तस्य लोपः संयोगान्तस्य पदस्य लोपः भवति संयोगान्तस्य पदस्य सुधाय इदं सम्पूर्णमपि संयोगान्तं पदमस्ति तस्य सम्पूर्णस्यापि पदस्य लोपः प्राप्तः तदा तत्र सूत्रम् आगतमासीत् अलोद्यस्य षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः स्थाने कार्यं तर्हि अन्त्यस्य अलः लोपः प्राप्तः तदनन्तरं वीणः प्रतिषेधो वाच्या इति वार्तिके निषेधः तथैव अत्रापि प्रश्नः अस्ति उदा उदः परयोः स्थास्तम्भोः स्थाने पूर्वसवर्णः भविष्यति तर्हि किं सम्पूर्णयोः स्थास्तम्भोः स्थाने भविष्यति वा अथवा कस्यचित् एकस्य वर्णस्य स्थाने भविष्यति वा इति प्रश्नः तत्समाधाने पुनः एकं सूत्रमस्ति आदेः इदमपि परिभाषासूत्रम् तस्मादित्युत्तरस्य इदं परिभाषासूत्रम् आदेः परस्य इदमपि परिभाषा अस्याप्यर्थः उभयमपि षष्ट्यर्थमस्ति यत्र परस्य इति पदम् अस्ति यत्र परस्य इति पदं तत्र आदेः इति पदम् उपदिष्टते तर्हि उदः स्थास्तम्भोः पूर्वस्य अस्मिन् सूत्रे परस्य इति पदम् आगतमस्ति न तस्मात् इत्युत्तरस्य इत्यस्मात् उत्तरस्य
उत्तर से देवा वदतु पर से देवा वदतु समाना एक पर ठीक है। तो यत्र नाम उदाह स्थास्तंभो पूर्व से भी सूत्रे पर से भी पदम अस्ति अतः आपका आदे इदम अपि पदम आदौ तस्मात्तर सूत्रा उत्तर पदम आगत उत्तर पदम दृष्ट्वा अस्मा सूत्रा आदे पदम ठीक। आप ऐसा समझ लीजिए जिस जिस सूत्र में तस्मात्तर सूत्र के बाद उत्तर से पद जाएगा वहां वहां आदे परस से आदे पद पहले उत्तर से जाएगा जैसे ही उत्तर से गया तो उससे आदे अतएव सूत्र से अर्था यत्र परस इति पद तत्र आदे इति पदम परस्ति पदम को भविष्यति यत्र तस्मादित्य तरस इत्यता उत्तर से गमिष्यति तत्र इति ठीक है। अतः अत्र आदे इदमपि पदम ठीक है। तरी अपना उदाहरण स्तंभ पूर्व से इत्यत्र आदे ही नमति आगत ठीक है। तरी स्थास्तंभ इत्यत्र षष्ठी अस्ति न तस्यैव आदे इत्यत्र संबंधः कर्तव्यः स्थास्तंभो आदे स्थास्तंभो आदे तेन अधुना निष्कर्षः अर्थः आगच्छति उदः अव्यवहित परयोः स्थास्तंभो आदे वर्णस्य स्थाने पूर्वसवर्णः उदः अव्यवहित परयोः उदः अव्यवहित परयोः स्थास्तम्भोः आदेः वर्णस्य स्थाने आदेः वर्णस्य स्थाने पूर्वसवर्णः उदः अव्यवहित परयोः स्थास्तम्भोः आदेः वर्णस्य स्थाने पूर्वसवर्णः वदति। अधुना एकः प्रयोगः अस्ति उत्थानम् अपरः अस्ति उत्तमम् ठीक है।
कुलः परः अस्ति न सरल अभ्यभित परः अस्ति न बीच में मध्ये कस्यापि व्यवधानं नास्ति तर्हि कुलः अभ्यभित परस्य स्थाः धातो आदेः वर्णस्य स्थाने पूर्वसवर्णः भवति तर्हि अत्र कुलः अभ्यभित परः स्था धातुः अस्ति तस्य आदिवर्णः कः अस्ति सकारः तस्य स्थाने पूर्वसवर्णः भविष्यति तर्हि पूर्वं किम् अस्ति तस्य सवर्णः समझ में आया उदाह अव्यभित परः यत्र स्था धातु भवति तस्य आदिवर्णस्य सकारस्य स्थाने पूर्व नाम पूर्वम यः तकारः अस्ति तस्य सवर्णः तर्हि सकारस्य स्थाने तकारस्य सवर्णः ठीक है समझ में आया तकारस्य कति सवर्णः पंच ता था ता था स्व का स्वाभि सवर्ण होता ही इसलिए दा को छोड़ना नहीं चाहिए दकार से सवर्ण दकार स्वाद पंच सवर्ण ता था ता ता ना ना, ना। एतेषु कः सकारस्य स्थाने स्यात् सकारस्य एते पञ्च सवर्णाः सन्ति एतेषु कश्चित् एकः सकारस्य स्थाने भविष्यति अधुना कः भवेत् ठीक तदा अस्माकं पाठलेखन सूत्रमस्ति स्थाने स्थाने निर्णयः कर्तव्यः यस्य स्थान साम्यम् अस्ति तस्य स्थाने साम्यम् सकारस्य उच्चारणस्थानं किम् सा सा दन्त्यः तर्हि सकारस्य उच्चारणस्थानं दन्ताः तेषु कस्य दन्ताः समेषां ता ता दा दा समेषामपि उच्चारणस्थानं दन्ताः तर्हि सर्वे भविष्यन्ति एवं तु खलु कश्चित् एकः भविष्यति तर्हि अत्र उच्चारणस्थाने एव समाधानं भवति तर्हि अस्माभिः तत्र सादृश्यं चतुर्प्रकारैः स्थानेन गुणेन मात्रया अर्थेन स्थानात् गुणप्रमाण च स्थानेन गुणेन अर्थेन प्रमाणेन पूर्वं स्थानेन द्रष्टव्यं स्थानेन न सम्भवति चेत् गुणेन द्रष्टव्यं गुणपदस्य अर्थः बाह्यप्रयत्नः बाह्यप्रयत्नेन तादृशं ठीक है अधुना आदौ वयं सकारस्य बाह्यप्रयत्नः कः के इति पश्यामः सकारस्य बाह्यप्रयत्नः के खर् प्रत्याहारे सकारः आगच्छति उच्यतां करो विवाराः श्वासा तर्हि विवारः श्वासः पुनः अघोषः एते त्रयः पुनः मृगाणां द्वितीयचतुर्थौ षलश्च महाप्राणा वर्गाणां प्रथम तृतीय पंचमाः यणश्चाल्पप्राणाः वर्गाणां द्वितीय चतुर्थौ षलश्च महाप्राणाः तर्हि षण् मध्ये अस्ति तस्मात् किमस्ति
बाह्य प्रयत्नः सकारस्य भवति। एते एव पञ्चसु यस्य भविष्यति सः सकारस्य स्थाने। ठीक है, खर प्रत्याहार तकार अस्ति, खर तस्मात् विवार श्वास घोषा तो अस्त महाप्राण अल्पप्राण तकार तस्मात् तकार से सकार से सजातीय तकार सदृश तकार तकारा भी कुत्र अस्ति खर प्रत्याहार अस्ति तकार से किम अस्ति तस्मात् विवार भी अस्ति श्वास भी अस्ति घोषा भी अस्ति दकार पश्यन्तु दकार पश्यामश्चेत् दकार हस् प्रत्याहार आगच्छति दकार कस्मिन् प्रत्याहारे हस् असा संवारा नादा दुस्तास्तो दकारस्य तु एकेन अपि संयोगः अस्ति पुनः दकारस्य अपि संयोगः दकार अपि हस् प्रत्याहारे अस्ति दकारस्य अपि संयोगः तर्हि सम्पूर्णं संयोगः केन साकम् अस्ति सकारस्य सकारेण साकम् अस्ति। ठीक है, सकारस्य बाह्य प्रयत्नाः सन्ति विवारः श्वासः अघोषः महाप्राणः एते एव तकारस्य तस्मात् सकारस्य सदृशः कः अस्ति अकारः अस्ति अतः गुणकृत् साम्यमादाय सकारस्य स्थाने दकारस्य सवर्णः हकारः भवति। समझ में आया नहीं आया? इसको नहीं आया? दकार के ये पांच सवर्ण है, इन्हीं में से कोई एक साके स्थान पर हो। पंचसु कहा भवे ये समस्या है, इस समस्या का समाधान स्थानांतरकर्मा सूत्र के द्वारा। पहले स्थान देखिए, स्थान सामने मिल जाए तो सीधा समाधान है। तो सकार का उच्चारण स्थान दंत है, इन पांचों का भी दंत है, इसलिए स्थान से व्यवस्था यहाँ पर नहीं हो सकती। तब हम बाह्य प्रयत्न के अनुसार व्यवस्था करते हैं। प्रत्येक वर्ण के चार चार बाह्य प्रयत्न जिनके चारों समान हो को एक दूसरे का सदृश माना जाए। सकार का बाह्य प्रयत्न क्या है? तो सकार के बाह्य प्रयत्न विवार श्वास अघोष और नाक, ये चारों ना तो नाके हैं, ना ही धाके हैं, ना ही दाके हैं, ना ही ताके, केवल खाके। उस बात सकार से चतुर्षा कहा अस्ति
समझने प्राप्त हुआ
ऐसे कहेंगे अलह परस्य झरह लोपास्या सवर्णे झरि और वा लोपास वा अलह परस्य झरह वा लोपास्या सवर्णे झरि पर अथवा हलः परस्य हलः परस्य सवर्ण जरा लोपा पितृशाखर भवे हला पर हल से पर में और सवर्ण झर से पूर्व में मतलब हल और झर के बीच में जो झर है उसका लोप हला परस तो हल से पर में होना चाहिए और सवर्ण झर अपने पूर्व से सवर्ण झर से अपने पूर्व में होना चाहिए तो जो बीच वाला झर है उदाहरण तो अच्छा अयम अपनी झर अस्त तो अयम
अलाहाबादा नस्ती अचाहाबादा नस्ती, ये भी जल है लेकिन इसके बाद जल नहीं। आयमो भी जल अस्ति अलाहाबादा अपि अस्ति किंतु सबर जरा पूर्वार अस्ति अतुल्य अच्छस्ति, किंतु आयम यहाँ जल अस्ति खकार रहा सह अलाहाबादा अपि अस्ति जरा पूर्वार अस्ति समरण कर यह छल हलाह परा भवे अपिच सवर्ण छराह पूर्व भवे तस्य छरा लोपा भवे अन्य से लोपा अयम यह सकार अस्ति सा हलाह परा अपि अस्ति सवर्ण छराह पूर्व अपि अस्ति तस्मात् तस्य प्रकारस्य विकल्पेन लोपा भवति चेत् झलाम जस झसी कौन सूत्र अस्ति तब 8453 अस्ति इदम 8455 अस्ति अतः झलाम जस झसी इति सूत्रा झलाम इति अनुवर्तते कौन अनुवर्तते झलाम इति बोलते
पंचसूत्राणि सन्ति उदः स्थास्तम्भो पूर्वस्य तस्मात् उत्तरस्य आदेः परस्य झरो झरि शबरे खलि पंचसूत्रीणि विधि सूत्राणि सन्ति तस्मात् तेषां प्रयोगे नाम रूपे प्रयोगः कर्तव्यः सूत्रद्वयं तु परिभाषासूत्रमस्ति तयोः प्रयोगे आवश्यकता उदाहस्थास्तम्भो पूर्वस्य इत्यस्य द्वाभ्यां सूत्राभ्यां सहयोगेन अर्थः भवति उदः अव्यभितपरयोः स्थास्तम्भोः आदेः वर्णस्य स्थाने पूर्वसवर्णः झरो झरि सवर्णे इति सूत्रस्य अर्थः अस्ति हलः परस्य सवर्ण झरव्यभित पूर्वस्य झरः खनिज Yeah.
अयमस्ति खर खरी परे जलास्तर किम भवति जग भवति तरीके से कहा भविष्य गकार से स्थाने तकारा ये तकारा भवति तेन और पूर्व वर्ण कहा सकार तस्मा प्रकार से सवर्ण सकार से स्थाने भविष्यति
तरीका भविष्य तकार में तद उद्दिष्टा आसित अत्र उद्दिष्टम अस्ति तोयत्र सकारस्य स्थाने कर्तव्यः अस्ति तर्हि सकारस्य स्थाने अत्र अपि तकारः इति तकारः भवति चेत् Bye.
ईदूदे द्विवचनं प्रदृश्यम् किल तत् आ एवं
ब्रह्मा ऋषि ब्रह्मा